त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधम् त्रिजन्म पापसंहारम् एक शिवार्पितम् त्रिशाकैर्बिल्वपत्रै च अच्छिद्रैः कोमलैः शुभैः तव करिष्यामि एकबिल्बम् शिवार्पितम् दर्शनम् बिल्बवृक्षस्य स्पर्शनम् पापनाशनम् अघोरपाप संहारम् एकबिल्बम् शिवार्पितम् सालग्रामेषु विप्रेषु तता केवन कूपयोः यज्ञकोटिसहस्राणाम् एकबीवम् शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्या एकबिल्बम् शिवार्पितम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्या प्रदानेन एकबिल्वम् शिवार्पितम् एकञ्च बिल्वपत्रे च कोटियज्ञ लभेत् महादेवेश्च पूजार्थम् एकबीबम् शिवार्पितम् काशीक्षेत्रे निवासम् च कालभैरव दर्शनम् गया प्रयागमे दृष्ट्या एकबीबम् शिवार्पितम् उमया सह देवेशम् वाहनम् नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकबिल्बम् शिवार्पितम् एकबिम्बम् शिवार्पितम्